ओम नमो भगवते वासुदेवाय। दशमस्कन्धः अथैक सप्ततितमोऽध्यायः। श्रीशुक उवाच इत्युदीरितमाकर्ण्य देवर्षे रुद्धवो ब्रवीत् सभ्यानामतमाज्ञाय कृष्णस्य च महामतिः। उद्धव उवाच यदुक्तमृषिणा देव साचिव्यं यक्षतस्त्वया कार्यं पैतृष्वसेयस्य रक्षा च शरणैषिणां। यष्टव्यं राजसूयेन दिक्चक्रजयिना विभो अतो जरासुतजय उभयार्थो मतो मम अस्माकं च महानरथो हेतेनैव भविष्यति। यशश्च तव गोविन्द राज्ञो बद्धान् विमुञ्चतः। स वै दुर्विषहो राजा नागायुतसमो बले बलिनामपि चान्येषां भीमं समबलं विना। द्वैरथे सतु जेतव्यो मा सताक्षौहिणीयुतः। ब्रह्मण्योऽभ्यर्थितो विप्रैर्न प्रत्याख्याति कर्हि चेत्। ब्रह्मवेषधरो गत्वा तं भिक्षेत वृकोदरः। हनिष्यति न सन्देहो द्वैरथे तव सन्निधौ। निमित्तं परमीशस्य विश्वसर्गनिरोधयोः। हिरण्यगर्भः सर्वश्च कालस्यारूपिणस्तव। गायन्ति ते विशदकर्मगृहेषु देव्यो राज्ञां स्वशत्रुवधमात्मविमोक्षणं च। गोप्याश्च कुञ्जरपतेर्जनकात्मजायाः। पित्रोश्च लब्धशरणमुनयो वयं च। जरासन्धवधः कृष्ण भूर्यर्थायोपकल्पते। प्रायः पाकविपाकेन तव चाभिमतः क्रतुः। श्रीशुक उवाच इत्युद्धव वचो राजन् सर्वतो भद्रमच्युतम्। देवर्षिर्यदुवृद्धाश्च कृष्णश्च प्रत्यपूजयन्। अथ दिशत्प्रयाणाय भगवान् देवकीसुतः। भृत्यान् दारुकजैत्रादि ननुज्ञाप्य गुरून् विभुः। निर्गमय्यावरोधान् स्वान् ससुतान् सपरिच्छदान् सङ्कर्षणमनुज्ञाप्य यदुराजं च शत्रुहन्। सूतोपनीतं स्वरथ मारुहद्गरुडध्वजम्। ततो रथाद्विपभटसादिनायकैः करालया परिवृत आत्मसेनया। मृदङ्गभेर् यानकशङ्खगोमुखैः प्रघोषघोषितककुभो निराक्रमात्। नृवाजिकाञ्चन शिविकाभिरच्युतं सहात्मजाः पतिमनुसुव्रतायुः। वराम्बराभरणविलेपनस्रजः सुसंवृता नृभिरसि चर्मपाणिभिः। नरोष्ट्रगो महिषखरास्वतर्यनः करेणुभिः परिजनवारयोषितः। स्वलङ्कृताः कटकुटिकम्बलाम्बरा द्युपस्करा
ययुरधियुज्य सर्वतः बलं बृहत् ध्वजपटच्छत्रचामरैर्वरायुधा भरणकिरीटवर्मभिः दिवांशुभिस्तुमुलरवं बभौरवेर्यथार्णवः क्षुभिततिमिङ्गिलोर्मिभिः अथो मुनिर्यदुपतिना सभाजितः प्रणम्य तं हृदि विदधद्विहाय सा निशम्य तत् व्यवसितमाहितार्हणो मुकुन्द सन् दर्शननिर्वृतेन्द्रियः राजदूतमुवाचेदं भगवान् प्रीणयन् गिरा माभैष्टदूतभद्रं वो घातयिष्यामि मागधम् इत्युक्तः प्रस्थितो दूतो यथावदवदन्नृपान् तेऽपि सन्दर्शनं सौरेः प्रत्यैक्षन्यन्मुमुक्षवः आनर्तसौवीरमरुस्तीर्त्वा विनशनं हरिः गिरीन्नदीरतीयाय पुरग्रामव्रजाकरान् ततो दृषद्वतीं तीर्त्वा मुकुन्दोऽथ सरस्वतीं पञ्चालानथमत्स्यांश्च शक्रप्रस्थमथागमात् तमुपागतमाकर्ण्य प्रीतो दुर्दर्शनं नृणाम् अजातशत्रुर्निरगात् सोपाध्यायः सुहृद्वृतः गीतवादित्रघोषेण ब्रह्मघोषेण भूयसा अभ्ययात् स हृषीकेशं प्राणाः प्राणमिवादृतः दृष्ट्वा क्लिन्नहृदयः कृष्णं स्नेहेन पाण्डवः चिराद्दृष्टं प्रियतमं सस्वजेथ पुनः पुनः दोर्भ्यां परिस्वाज्य रमामलालयं मुकुन्दगात्रं नृपतिर्हता शुभः लेभे परां निर्वृतिमाश्रुलोचनो हृष्या तनुर्विस्मृतलोकविभ्रमः तं मातुलेयं परिराभ्यनिर्वृतो भीमः स्मयन् प्रेम जवाकुलेन्द्रियः यमौ किरीटी च सुहेतमं मुदा प्रवृद्धबाष्पाः परिरेभिरेच्युताम् अर्जुनेन परिष्वक्तो यमाभ्यामभिवादितः ब्राह्मणेभ्यो नमस्कृत्य वृद्धेभ्यश्च यथार्हतः मानितो मानयामास कुरुसृञ्जय कैकयान् सूतमागधगन्धर्वा वन्दिनश्चोपमन्त्रिणः मृदङ्गशङ्खपटः वीणापणवगोमुखैः ब्राह्मणाश्चारविन्दाक्षं तुष्टुवुर्ननृतुर्जगुः एवं सुहृद्भिः पर्यस्तः पुण्यश्लोकशिखामणिः संस्तूयमानो भगवान् विवेशालङ्कृतं पुरां संसिक्तवर्त्मकरिणां मदगन्धतोयैश्चित्रध्वजैः कनकतोरणपूर्णकुम्भैः मृष्टात्मभिर्नवदुकूलविभूषणस्रक् गन्धैर्नृभिर्युवतिभिश्च विराजमानम्
उद्दीप्त दीप बलिभिः प्रतिशद मजाल निर्यात धूप रुचिरं विलसत् पताकं मूर्धन्य हेम कलशैरजतोरु श्रृङ्गैर्जुष्टं ददर्श भवनैः कुरुराज धाम। प्राप्तं निशम्य नरलोचन पान पात्र मौत्सोक्य विश्लथित केश दुकूल बन्धाः सद्यो विसृज्य गृहकर्म पतिश्च तल्पे द्रष्टुं ययुर्युवतयः स्म नरेन्द्र मार्गे तस्मिन् सुसंकुल इभास्वरथ द्विपद्भिः कृष्णं सभार्यमुपलभ्य गृहाधिरूढाः नार्यो विकीर्य कुसुमैर्मनसोपगुह्य सुस्वागतं विदधुरुत्स्मय वीक्षितेन ऊचुः स्त्रियः पथि निरीक्ष्य मुकुन्द पत्नीस्तारा यथोरुपसहाः किमकार्यमूभिः यच्चक्षुषां पुरुषमौलिरुदारहास लीलावलोककलयोत्सवमातनोति तत्र तत्रोपसंगम्य पौरा मंगलपाणयः चक्रुः सपर्यां कृष्णाय श्रेणीमुख्या हतैन सह अन्तःपुरजनैः प्रीत्या मुकुन्दः फुल्ललोचनैः ससंभ्रमैरभ्युपेतः प्राविशद् राजमन्दिरम् पृथा विलोक्य भ्रात्रेयं कृष्णं त्रिभुवनेश्वरं प्रीतात्मोत्थाय पर्यङ्कात् सस्नुषा परिसस्वजे गोविन्दं गृहमानीय देवदेवे समादृतः पूजायां नाभिदत्कृत्यं प्रमोदोपहतो नृपः पितृश्वशुरगुरुस्त्रीणां कृष्णश्चक्रेऽभिवादनं स्वयं च कृष्णया राजन् भगिन्या चाभिवन्दितः श्वश्र्वा सञ्चोदिता कृष्णां कृष्णपत्नीश्च सर्वशः आनर्च रुक्मिणीं सत्यां भद्रां जाम्बवतीं तथा कालिन्दीं मित्रविन्दां च सैव्यां नाग्नजितीं सतीं अन्याश्चाभ्यागतायास्तु वासः श्रृङ्गमण्डनादिभिः सुखं निवासयामास धर्मराजो जनार्दनं ससैन्यं सानुगामात्यं सभार्यं च नवं नवं तर्पयित्वा खाण्डवेन वह्निं फाल्गुनसंयुतः मोचयित्वा मयं येन राज्ञे दिव्या सभा कृता उवास कतिचिन्मासान् राज्ञः प्रियचिकीर्षया विहरन् रथमारुह्य फाल्गुनेन भटैर्वृतः ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णस्येन्द्रप्रस्थगमनं नामैकसप्ततितमोऽध्यायः श्रीकृष्णार्पणमस्तु।